देव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्री गुरुदेव भगवान, प्यारे हनुमान जी सरकार, प्यारे कृष्ण कन्हैया, सभी लोग सुंदर सुंदर आसन पर बैठ के हमारे संग सत्संग करिए। श्री शंकर पार्वती जी महाराज, सभी लोग सुंदर सुंदर आसन पर बैठ के हमारे संग सत्संग करिए। जो सुमिरत सिद्धि होए, गणनायक करिवर वदन, करहु अनुग्रह सोई, बुद्धि राशि शुभ गुण सदन, मूक होई बाचाल, पंगु चढ़े गिरिवर गहन, जासु कृपा सुदयाल, द्रवहु सकल कलिमल दहन, नील सरोरुह श्याम, तरुण अरुण बारिद नयन, करहु सुमम और धाम, सदा क्षीर सागर शयन, कुंदेन्दु समदेह उमा रमन करुणा अयन, जाहि दीन परनेह, करहु कृपा मर्दन मयन, बंदौ गुरुपद कंज, कृपा सिंधु नर रूप हरि, महामोह तम पुंज, जासु वचन रवि कर निकर, प्रणवउ पवन कुमार, खलवन पावक ज्ञान घन, जासु हृदय आगार, बसहि राम सर चाप धरि। बोलो गुरुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद् भागवते द्वादश स्कंधे अथ द्वादशो अध्यायः। सप्तम दिवस की कथा चल रही है। कथा समापन की ओर जा रही है। श्री सूत उवाच, नमो धर्माय महते, नमः कृष्णाय वेधसे, ब्राह्मणेभ्यो नमस्कृत्य, धर्मान् वक्ष्ये सनातनान्, एतद्वः कथितं विप्रा, विष्णुश्चरितम् अद्भुतं, भवद्भिर्यदहं पृष्टो नराणां पुरुषोचितम्, अत्र संकीर्तितः साक्षात् सर्वपापहरो हरिः, नारायणो हृषीकेशो, भगवान् सात्वतां पतिः, अत्र ब्रह्म परं गुह्यं, जगतः प्रभवाप्ययं, ज्ञानं च तदुपाख्यानं, प्रोक्तं विज्ञानसंयुतं, भक्तियोगः समाख्यातो, वैराग्यं च तदाश्रयं, पारीक्षितम् उपाख्यानं, नारदाख्यानमेव च, प्रायोपवेशो राजर्षेर्विप्रशापात् परीक्षितः, शुकस्य ब्रह्मर्षभस्य संवादश्च परीक्षितः, योगधारणयोत्क्रान्तिः संवादो नारदाजयोः, अवतारानुगीतं च सर्गः प्राधानिको घृतः, विदुरोद्धवसंवादः क्षत्रमैत्रेययोस्ततः, पुराणसंहिता प्रश्नो महापुरुषसंस्थितिः, ततः प्राकृतिकः सर्गः सप्तवैकृतिकाश्च ये, ततो ब्रह्माण्डसम्भूतिर्वैराजः पुरुषो यतः, कालस्य स्थूलसूक्ष्मस्य गतिः पद्मसमुद्भवः, भुव उद्धरणीम्भोधेर्हिरण्याक्षवधो यथा, हिरण्याक्षवधो यथा, ऊर्ध्वतिर्यग्वाक्सर्गो रुद्रसर्गस्तथैव च, अर्धनारीनरस्याथ यतः स्वायम्भुवो मनुः, शतरूपा च या स्त्रीणाम् आद्या प्रकृतिरुत्तमा, संतानो धर्मपत्नीनां कर्दमस्य प्रजापतेः,
अवतारो भगवतः कपिलस्य महात्मनः देवहूत्याश्च संवादः कपिलेन च धीमता नवब्रह्मसमुत्पत्तिर्दक्षयज्ञविनाशनं ध्रुवस्य चरितं पश्चात् प्रथोः प्राचीनवर्हिषः नारदस्य च संवादस्ततः प्रयव्रतं द्विजाः नाभेस्ततोऽनुचरितं ऋषभस्य भरतस्य च द्वीपवर्षसमुद्राणां गिरिनद्युपवर्णनं ज्योतिश्चक्रस्य संस्थानं पातालनरकस्थितिः दक्षजन्मप्रचेतोभ्यस्तत्पुत्रीणां च सन्ततिः यतो देवासुरनराः तिर्यङ्गनखगादयः त्वाष्ट्रस्य जन्मनिधनं पुत्रयोश्च दितेर्द्विजाः दैत्येश्वरस्य चरितं प्रह्लादस्य महात्मनः मन्वन्तरानुकथनं गजेन्द्रस्य विमोक्षणं मन्वन्तरावताराश्च विष्णोर्हयशिरादयः कौर्मं धान्वन्तरं मात्स्यं वामनं च जगत्पतेः क्षीरोदमथनं तद्वद अमृतार्थे दिवौकशम् देवासुरमहायुद्धं राजवंशानुकीर्तनम् इक्ष्वाकुजन्म तद्वंश सुद्युम्नस्य महात्मनः इलोपाख्यानमन्त्रोक्तं तारोपाख्यानमेव च सूर्यवंशानुकथनं शशादाद्यानृगादयः शौकन्यं चाथ शर्यातेः ककुत्स्थस्य च धीमतः खट्वाङ्गस्य च मान्धातुः सौभरे सगरस्य च रामस्य कौशलेन्द्रस्य चरितं किल्बिषापहं निमेरङ्गपरित्यागो जनकानां च सम्भवः रामस्य भार्गवेन्द्रस्य निक्षत्रकर्णं भुवः ऐलस्य सोमवंशस्य ययातेर्नहुषस्य च दौश्यन्तेर्भरतस्यापि सन्तनोस्तत्सुतस्य च ययातेर्ज्येष्ठपुत्रस्य यदुर्वंशोऽनुकीर्तितः यत्रावतीर्णो भगवान् कृष्णाख्यो जगदीश्वरः वसुदेवगृहे जन्म ततो वृद्धिश्च गोकुले तस्य कर्माण्यपाराणि कीर्तितान्यसुरद्विषः पूतनासुपयः पानं शकटोच्चाटनं शिशोः तृणावर्तस्य निष्पेषस्तथैव वकवत्सयोः धेनुकस्य सहभ्रातुः प्रलम्बस्य च संक्षयः गोपानां च परित्राणं दावाग्निः परिसर्पतः दमनं कालियस्याहेर्महाहेर्नन्दमोक्षणं व्रतचर्या तु कन्यायां यत्र तुष्टोच्युतो व्रतैः प्रसादो यज्ञपत्नीभ्यो विप्राणां चानुतापनं गोवर्धनोद्धारणं च शक्रस्य शुरभेरथ यज्ञाभिषेकं कृष्णस्य
स्त्रीभिः क्रीडा च रात्रिषु शङ्खचूडस्य दुर्बुद्धिर्वधूरिष्टस्य केशिनः अक्रूरागमनं पश्चात् प्रस्थानं रामकृष्णयोः ब्रजस्त्रीणां विलापश्च मथुरालोकनं ततः गजमुष्टिकचाणूर कंसादीनां च यो वधः व्रतस्यानयनं सूनोः पुनः सान्दीपनेर्गुरोः मथुरायां निवसता यदुचक्रस्य यत्प्रियं कृतमुद्धबरामाभ्यां युतेन हरिणा द्विजाः जरासन्धसमानीत सैन्यस्य बहुशो वधः घातनं यवनेन्द्रस्य कुशस्थल्या निवेशनम् आदानं पारिजातस्य सुधर्मायाः सुरालयात् रुक्मिण्या हरणं युद्धे प्रमध्ये दुषितो हरेः हरस्य जृम्भणं युद्धे बाणस्य भुजकृन्तनं प्राग्ज्योतिषपतिं हत्वा कन्यानां हरणं च यत् चैत्यपौण्ड्रकसाल्वानां दन्तवक्त्रस्य दुर्मतेः सम्बरो द्विविधः पीठो मुरः पञ्चजनादयः माहात्म्यं च वधस्तेषां वाराणस्याश्च दाहनं भारावतरणं भूमेर्निमित्तीकृत्य पाण्डवान् विप्रशापापदेशेन संहारः स्वकुलस्य च उद्धवस्य च संवादो वासुदेवस्य चाद्भुतः यत्रात्मविद्या ह्यखिला प्रोक्ता धर्मविनिर्णयः ततो मर्त्यपरित्याग आत्मयोगानुभावतः युगलक्षणवृत्तेश्च कलौ नृणामुप्लवः चतुर्विधश्च प्रलये उत्पत्तिस्त्रिविधा तथा देहत्यागश्च राजर्षिर्विष्णुरातस्य धीमतः शाखाप्रणयनं ऋषिर्मार्कण्डेयस्य सत्कथा महापुरुषविन्यासः सूर्यस्य जगदात्मनः इति चोक्तं द्विजश्रेष्ठा यत् पृष्टोऽहमिहास्मि वः लीलावतारकर्माणि कीर्तितानि सर्वशः पतितः स्खलितश्चार्तः क्षुत्वा वा विवशो ब्रुवन् हरैनम् इति उच्चैर्मुच्यते सर्वपातकात् संकीर्त्यमानो भगवान् अनन्तः श्रुतानुभावो व्यसनं हि पुंसां प्रविश्य चित्तं विधुनोत्यशेषं यथा तमोर्को भ्रमिवाति वातः मृषा गिरस्ता ह्यसतीरसत्कथा न कथ्यते यद् भगवान् अधोक्षजः तदेव सत्यं तदुहैव मङ्गलं तदेव पुण्यं भगवद्गुणोदयं तदेव रम्यं रुचिरं नवं नवं तदेव शश्वन्मनसो महोत्सवं तदेव शोकार्णवशोषणं नृणां यदुत्तमश्लोकयशोऽनुगीयते न तद्वचश्चित्रपदं हरेर्यशो जगत्पवित्रं प्रगृहीत कर्हिचित् तद्ध्वाङ्गच्छतीर्थं न तु हंससेवितं यत्राच्युतस्तत्र हि साधवो मलाः सभाग्विसर्गो जनताघसम्प्लवो यस्मिन् प्रतिश्लोकं बद्धवत्यपि नामान्यनन्तस्य यशोऽङ्कितानि या
शृण्वन्ति गायन्ति गुणन्ति साधवः नैष्कर्म्यम् अपि अच्युत भाववर्जितं न शोभते ज्ञानमलं निरञ्जनं कुतः पुनः शश्वद्भद्रमीश्वरे न ह्यर्पितं कर्म यदप्यनुत्तमं यशः श्रियामेव परिश्रमः परो वर्णाश्रमाचार तपः श्रुतादिषु अविस्मृतिः श्रीधरपादपद्मयोर्गुणानुवाद श्रवणादिभिर्हरेः अविस्मृतिः कृष्णपदारविन्दयोः स्थिरोत्यभद्राणि समं तनोति च सत्त्वस्य शुद्धिं परमात्मभक्तिं ज्ञानं च विज्ञानविरागयुक्तम् यूयं द्विजाग्रयावत् भूरिभागा यच्छस्ववदात्मन्ये अखिलात्मभूतं नारायणं देवं देवमीशम् अजस्रभावा भजता विवेश्य अहं च संस्मारित आत्मतत्त्वं श्रुतं पुरा मे परमर्षि वक्त्रात् पायोपवेशे नृपतेः परीक्षितः सदस्य ऋषीणां महतां च शृण्वताम् एतद्वः कथितं विप्राः कथनीयोरुकर्मणः माहात्म्यं वासुदेवस्य सर्वाशुभविनाशनं य एवं श्रावयेन्नित्यं यामक्षणं नन्यधीः श्रद्धावान्योऽनुशृणुयात् पुनात्यात्मानमेव सः द्वादश्याम् एकादश्यां वा शृण्वन्नायुष्यवान् भवेत् पठत्यनश्नन् प्रयतः ततो भवत्यपातकी पुष्करे मथुरायां च द्वारवत्यां यतात्मवान् उपोष्य संगीतामेतां पठित्वामुच्यते भयात् देवता मुनयः सिद्धाः पितरो मनवो नृपाः यच्छन्ति कामान् गृणतः शृण्वतो यस्य कीर्तनात् ऋचो यजूंसि सामानि द्विजोधीत्यानुविन्दते मधुकुल्या घृतकुल्याः पयः कुल्याश्च तत्फलं पुराणसंहितामेताम् अधीत्य प्रयतो द्विजः प्रोक्तं भगवता यत्तु तत्पदं परमं व्रजेत् विप्रोधीत्याप्नुयात् प्रज्ञां राजन्यो दधिमेखलां वैश्यो निधिपतित्वं च शूद्रः शुद्धेत पातकात् कलिमलसङ्घतिकालनोऽखिलेशो हरिरित्रत्र न गीयते ह्यभीक्ष्णम् इह तु पुनर्भगवान् शेषमूर्तिः परिपठितोऽनुपदं कथाप्रसङ्गैः तमहं जमनन्तम् आत्मतत्त्वं जगद उदय स्थिति संयमात्मशक्तिं द्युपतिभिर्ज जसकृशङ्कराद्यैर्दुरवशितस्तम् अच्युतं नतोऽस्मि उपचितनवशक्तिभिः उपरिचित स्थिर जंगमालयाय न्युपरिचित स्थिर जंगमालयाय भगवत उपलब्धि मात्र धामने सूर्यशुभाय नमः सनातनाय स्वसुख निभृत चेतास्तद व्युदस्तान्यभावो अप्यजित रुचिर्लीला कृष्ट सारस्तदीयं व्यतनुत कृपया यस्तत्त्वदीपं पुराणं तमखिलव्रजनघ्नं व्याससूनुं नतोऽस्मि। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां 12 स्कन्धे
द्वादश स्कंधार्थ निरूपणम नाम 12वां अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ त्रयोदशो अध्यायः। श्रीसूतुवाच यं ब्रह्मा वरुणेन्द्र रुद्रमरुतः स्तुवन्ति दिव्यैस्तवैर्वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। पृष्ठे भ्राम्यदमन्दमन्दर गिरिग्रावाग्रकण्डूयनान् निद्रालोहकमठाकृते भगवतः श्वासानिलाः पान्तु वः यत् संस्कारकलानुवर्तन् वशाद् बेलानिभेनाम्भसां यातायातं तन्द्रितं जलनिधेर्नाद्यापि विश्रामयति पुराणसङ्ख्यासम्भूतिमस्य वाक्यप्रयोजने दानं दानास्य माहात्म्यं पाठादेश्च निबोधत। ब्राह्मं दशसहस्राणि पाद्मं पञ्चोनषष्टि च श्रीवैष्णवं चतुर्विंशतिसैवकं दशाष्टौ श्रीभागवतं नारदं पञ्चविंशतिः मार्कण्डं नववाहनं च दशपञ्चचतुःशतं चतुर्दश भविष्यं स्यात् तथा पञ्चशतानि च दशाष्टौ ब्रह्मवैवर्तं लिङ्गमेकादशैव तु चतुर्विंशतिवाराहम् एकाशीतिसहस्रकं स्कान्दं शतं तथा चैकं वामनं दशकीर्तितं कौर्मं सप्तदशाख्यातं मात्स्यं तत्तु चतुर्दश एकोनविंशतिसौपर्णं ब्रह्माण्डं द्वादशैव तु एवं पुराणसन्दोहश्च चतुर्लक्ष उदाहृतः तत्राष्टादशसहस्रं श्रीभागवतमिष्यते। इदं भगवता पूर्वं ब्रह्मणेनाभिपङ्कजे स्थिताय भवभीताय कारुण्यात् सम्प्रकाशितम् आदिमध्यावसानेषु वैराग्याख्यानसंयुतं हरिलीलाकथावृतां ऋतानन्दितसत्सुरं सर्ववेदान्तसारं यद् ब्रह्मात्मैकत्वलक्षणं वस्त्वद्वितीयं तन्निष्ठं कैवल्यैकप्रयोजनं प्रौष्ठपद्यां पौर्णमास्यां हेमसिंहसमन्वितं ददाति यो भागवतं सा याति परमां गतिं राजन्ते तावदन्यानि पुराणानि शतां गणे यावन्न दृश्यते साक्षात् श्रीमद्भागवतं परं सर्ववेदान्तसारं हि श्रीभागवतमिष्यते तद्रसामृततृप्तस्य नान्यत्र स्याद्रतिः क्वचित् निम्नगानां यथा गङ्गा देवानामच्युतो यथा वैष्णवानां यथा शम्भुः पुराणानामिदं तथा क्षेत्राणां चैव सर्वेषां यथा काशी ह्यनुत्तमा तथा पुराणव्रातानां श्रीमद्भागवतं द्विजाः। श्रीमद्भागवतं पुराणम् अमलं यद्वैष्णवानां प्रियं यस्मिन् पारमहंस्यम् एकम् अमलं ज्ञानं परं गीयते तत्र ज्ञानविरागभक्तिसहितं नैष्कर्म्यम् आविष्कृतं
तच्छृण्वन् विपठन् विचारण परो भक्त्या विमुच्य नरः कस्मै येन विभासितो अयमतुलो ज्ञानप्रदीपः पुरा तद्रूपेण च नारदाय मुनये कृष्णाय तद्रूपिणा योगीन्द्राय तदात्मनाथ भगवद्राताय कारुण्यतस्तच्छुद्धं विमलं विशोकम् अमृतं सत्यं परं धीमहि। नमस्तस्मै भगवते वासुदेवाय साक्षिणे य इदं कृपया कस्मै व्याचचक्षे मुमुक्षुवे योगीन्द्राय नमस्तस्मै सुखाय ब्रह्मरूपिणे संसारसर्पदष्टं यो विष्णुरातममुमोचत भवभवे यथा भक्तिः पादयोस्तौ जायते तथा कुरुष्व देवेश नाथस्त्वं नो यतः प्रभो नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणमो दुःखशमनस्तं नमामि हरिं परिम् इति श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसहस्रां पारमहंस्यां संहितायां 12 स्कन्धे 13 अध्यायः इति 12 स्कन्धः समाप्तः। सम्पूर्णो अयं ग्रन्थः त्वदीयं वस्तु गोविन्द तुभ्यमेव समर्पये तेन त्वदङ्घ्रिकमले रतिं मे यच्छ शाश्वतीम्। बोलो वृंदावन बिहारी लाल की जय। श्रीमद्भागवत महापुराण पूरा हो चुका है और अभी है बाकी श्रीमद्भागवत महात्म्यम। कल से 2 दिन की कथा बची है, या कल की या 2 दिन की, बस जैसी प्रभु की मर्जी। त्वदीयं वस्तु गोविंदम तुभ्यमेव समर्पयेत्।